ॐ वन्दनीयाय नमः। ॐ वदान्यकाय नमः। ॐ वृत्ताकाराय नमः। ॐ वेणुबाणये नमः। ॐ वीणादण्डधराय नमः। ॐ हराय नमः। ॐ हैमीढ्याय नमः। ॐ ओदुसुभगाय नमः। ॐ हौत्रज्ञाय नमः। ॐ ओजस्ताम्पदये नमः। ॐ पवमानाय नमः। ॐ प्रजातन्तुप्रदाय नमः। ॐ दण्डविनाशनाय नमः। ॐ निमील्याय नमः। ॐ निमिषार्थज्ञाय नमः। ॐ निमिषाकारकरणाय नमः। ॐ लिङ्गुलाभाय नमः। ॐ निराकाराय नमः। ॐ लक्ष्मीवन्द्याय नमः। ॐ वरप्रभवे नमः। ॐ विडाज्ञाय नमः। ॐ पिङ्गलावासाय नमः। ॐ सुषुम्नामध्यसम्भवाय नमः। ॐ भिक्षाटनाय नमः। ॐ भीमवर्चसे नमः। ॐ वरकीर्तये नमः। ॐ समेक्षणाय नमः। ॐ वचोदीताय नमः। ॐ वरनिधये नमः। ॐ परिगोत्रे नमः। ॐ प्रमाणकाय नमः। ॐ अप्रमेयाय नमः। ॐ अनिरुद्धाय नमः। ॐ अनध्यादिसुखप्रयाय नमः। ॐ वेषप्रियाय नमः। ॐ विषग्राहाय नमः। ॐ वरदा नगरोत्तमाय नमः। ॐ विपिनाय नमः। ॐ वेदसाराय नमः। ॐ वेदान्त्यपरिदोषिताय नमः। ॐ वक्रकामाय नमः। ॐ वस्त्रपते नमः। ॐ वरदात्रे नमः। ॐ विमानपते नमः। ॐ वज्रकान्ताय नमः। ॐ वंशकराय नमः। ॐ मधुरक्षविराजाय नमः। ॐ वप्रक्रीडाय नमः। ॐ विप्रपूज्याय नमः। ॐ वेदाराशये नमः। ॐ चलया ॐ चलालकाय नमः। ॐ कोलाहलाय नमः। ॐ प्रौढनेत्राय नमः। ॐ प्रौढास्याय नमः। ॐ कमलावृते नमः। ॐ गुज्जिरेढ्याय नमः। ॐ मञ्जुवाससे नमः। ॐ क्रियामानाय नमः। ॐ क्रियाप्रदाय नमः। ॐ क्रीडानाथाय नमः।